श्रीमदः पय्यदीक्षितेन्द्ररचिता मार्गसहायलिङ्गस्तुतिः पयोनदीतीरनिवासलिङ्गं बालार्ककोटिप्रतिमं त्रिनेत्रं पद्मासनेनार्चितदिव्यलिङ्गं वन्दामहे मार्गसहायलिङ्गं गङ्गातरङ्गोल्लसदुत्तमाङ्गम् गजेन्द्रचर्माम्बरभूषिताङ्गं गौरीमुखाम्भोजविलोलभृङ्गं वन्दामहेमार्गसहायलिङ्गम् सुकङ्कणीभूतमहाभुजङ्गं संज्ञानसम्पूर्णनिजान्तरङ्गं सूर्येन्दुबिम्बानलभूषिताङ्गं वन्दामहेमार्गसहायलिङ्गम् भक्तप्रियं भावविलोलभृङ्गं भक्तानुकूलामलभूषिताङ्गं भावैकलोक्यान्तरमादिलिङ्गं वन्दामहेमार्गसहायलिङ्गम् सामप्रियं सौम्यमहेशलिङ्गं सामप्रदं सौम्यकटाक्षलिङ्गं वामाङ्गसौन्दर्यविलोलिताङ्गम् वन्द महेमार्गसहायलिङ्गम् पञ्चाक्षरीभूतसहस्रलिङ्गं पञ्चामृतस्नानपरायणाङ्गं भोजविलोलभृङ्गम् वन्द महेमार्गसहायलिङ्गम् वन्दे सुराराधितपादपद्मम् श्रीश्यामवल्लीरमणं महेशं वन्दे महामेरुशरासनं शिवं वन्दे सदा मार्गसहायदेवम् इति श्रीमद्भारद्वाजकुलजलधिकौस्तुभ नित्याग्निहोत्रिमीमांसुकमूर्धन्य श्रीकण्ठमतप्रतिष्ठापनाचार्य चतुरधिकशतप्रबन्धनिर्वाहक श्रीमद् अद्वैतविद्याचार्यविश्वजिद्याजि श्रीरङ्गराजा ध्वरिवरसूनु श्रीमदप्पय्यदीक्षितेन्द्र रचिता मार्गसहायलिङ्गस्तुतिः सम्पूर्णा